ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती दीनामवित्रियवतु गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमो नमः। ओं ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। नूरीदिशोमापराधाः येन सपत्ना अपदे भवन्विन्द्राग्निभ्यामो बाधामहे तान् वसवो रुद्रादित्यानपरिस्पृशं मेघ्रं चेत्मोघ्रं चेत्तारिमितराजमक्रन्न अर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धनजिति स्वजिज्ञः इमन्ना यज्ञं विहवेदस्वास्य कुर्मो हरिवो मेदिनन्त्वा देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सानो मन्द्रेशमूर्जं दुहानाधेनुर्वागस्मानुपदुष्टुतैतु अयं मुहूर्तः सुमुहूर्तो अस्तु। एतस्मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता फलसिद्धिरस्तु शुभमस्तु। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं स्वाह्याभ्यन्तररुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। आचम्या ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा। हस्तं प्रक्षालय गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः मध्वनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षयाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामवरोधेन ब्रह्मकर्मसमारभे। ओमापोज्योतिरसोमृतं ब्रह्मभूर्भुवस्सुवरो यजमानस्य उपात्त समस्त दुर्दक्षयद्वारा श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभनमुहूर्ते श्री महाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योर्मध्यदेशे यजमानस्य आश्रितविप्रगृहे लक्ष्मीनिवासगृहे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन स्वस्ति श्री क्रोधिनाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे अद्य तृतीयां शुभवासरे बृहस्पतिवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्णे एवं गुणविशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रः नामधेयः आत्रेयस गोत्रः गणेश शर्मा नामधेयः धर्मपत्नी समेतस्य श्रीमान् श्रीमतः गोत्रोद्भवस्य आत्रेयस गोत्रोद्भवस्य गणेश शर्मा नामधेयस्य धर्मपत्न्याः भानुकोटेश्वरी नामधेयवत्याः यजमानस्य सहकुटुम्बानां यजमानस्य ज्येष्ठकुमार्याः आत्रेयस गोत्रोत्याः श्रीदेवी नामधेयवत्याः यजमानस्य कनिष्ठकुमार्याः आत्रेयस गोत्रवत्याः सर्वाणी नामधेयवत्याः यजमानस्य समातृकस्य आत्रेयस गोत्रवत्याः श्रीलक्ष्मी नामधेयवत्याः यजमानस्य सहकुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं यजमानस्य गोत्रोद्भवस्य भारद्वाज गोत्रोद्भवस्य लक्ष्मी श्रीनिवास शर्मा नामधेयस्य धर्मपत्न्याः पद्मजा नामधेयवत्याः यजमानस्य ज्येष्ठकुमारस्य चरन्ते सुब्रह्मण्य भास्कर कुमार चंद्रहास शर्मा नामधेयस्य यजमानस्य कनिष्ठकुमारस्य भारद्वाज गोत्रोद्भवस्य श्रीवेंकट श्रीहांस पूर्णकुमार कुमार शर्मा नामधेयस्य यजमानस्य सहकुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं यजमानस्य गोत्रोद्भवस्य
पुलिगोलगोत्रोद्भवस्य रमारेड्डी नामधेयस्य चित्ता नक्षत्रे तुलारासो जातस्य धर्मवत्याः दीप्ति नामधेयवत्याः पूर्वाभाद्रा नक्षत्रे मीनरासो जातवत्याः यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानसः नागुलगोत्रोद्भवस्य बृन्दा नामधेयवत्याः उत्तराभाद्रा नक्षत्रे मीनरासो जातवत्याः चन्द्रकुमारी नामधेयवत्याः स्रवन्ती नामधेयवत्याः श्रवणा नक्षत्रे मकररासो जातवत्याः यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानसः श्रीवत्सगोत्रोद्भवस्य सतीश कुमार नामधेयस्य धनिष्ठा नक्षत्रे कुम्भरासो जातस्य स्वाति नामधेयवत्याः उत्तरफल्गुनी नक्षत्रे कन्यारासो जातवत्याः यजमानस्य जयसाहि सुकेत नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य यजमानस्य षण्मुखसाहि श्रीवत्ससाकेत नामधेयस्य पूर्वाभाद्रा नक्षत्र जातस्य यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानसः हरितसगोत्रोद्भवस्य वेङ्कटसाहि श्रवन्नामधेयस्य उत्तराभाद्रा नक्षत्रे मीनरासो जातस्य यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानसः कौण्डिन्यसगोत्रोद्भवस्य श्रीलतामूर्ति नामधेयवत्याः आश्लेषा नक्षत्रे कर्काटकरासो जातवत्याः यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानसः वाल्मीकिगोत्रोद्भवस्य तरुन्नामधेयस्य स्वाति नक्षत्रे तुलारासो जातस्य गायत्री अभिनिका नामधेयवत्याः अश्विनी नक्षत्रे मेषरासो जातवत्याः अभिता नामधेयवत्याः हस्ता नक्षत्रे कन्यारासो जातवत्याः यजमान महिता नामधेयवत्याः मखा नक्षत्रे सिंहरासो जातवत्याः यजमानसः कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं यजमानस्य गोत्रोद्भवस्य कौण्डिन्यसगोत्रोद्भवस्य आनन्दबाबु नामधेयस्य माधवी नामधेयवत्याः जयचन्द्र नामधेयस्य पुनीत नामधेयस्य भारती कस्तूरी नामधेयवत्याः सहकुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य पाण्डुकुलगोत्रोद्भवस्य साई अखिल आदित्य नामधेयस्य मृगशीर्षा नक्षत्रे वृषभरासो जातस्य यजमानस्य सहकुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य भारद्वासगोत्रोद्भवस्य श्री साई लक्ष्मी कीर्ति नामधेयवत्याः ज्येष्ठा नक्षत्रे वृश्चिकरासो जातवत्याः यजमानस्य सहकुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य भारद्वासगोत्रोद्भवस्य वाणी वेदुला नामधेयवत्याः पुष्यमी नक्षत्रे कर्काटकरासो जातस्य जातवत्याः वेङ्कटेश्वर नामधेयस्य हस्ता नक्षत्रे कन्यारासो जातस्य श्रीकर नामधेयस्य पूर्वाभाद्रा नक्षत्रे मीनरासो जातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य विल्लिजर्लगोत्रोद्भवस्य सत्यप्रकाश नामधेयस्य पुनर्वसु नक्षत्रे कर्काटकरासो जातस्य पद्मसौजन्या नामधेयवत्याः पुब्बा नक्षत्रे सिंहरासो जातस्य तन्वी नामधेयवत्याः स्वाति नक्षत्रे तुलारासो जातवत्याः रिया नामधेयवत्याः पूर्वाषाढा नक्षत्रे धनुरासो जातवत्याः यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य इन्नोलगोत्रोद्भवस्य सम्मिरेड्डी नामधेयस्य सुहासिनी नामधेयवत्याः रेवती नक्षत्रे मीनरासो जातवत्याः श्रीहर्षिणी नामधेयवत्याः धनिष्ठा नक्षत्रे कुम्भरासो जातवत्याः सर्वाणी नामधेयवत्याः रेवती नक्षत्रे मीनरासो जातवत्याः यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानसः प्रवीणपालगोत्रोद्भवस्य श्रीरामाराव नामधेयस्य अश्विनी नक्षत्रे कर्काटकरासो जातस्य यजमानसः कुटुम्बाना उमालक्ष्मी वेङ्कटरत्न नूकेश्वरी पापायम्मा नामधेयवत्याः कृत्तिका नक्षत्र जातवत्याः यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य शिवगोत्रोद्भवस्य वेङ्कटरत्नं नामधेयस्य ज्येष्ठा नक्षत्र जातस्य सुजातारत्नं नामधेयवत्याः धनिष्ठा नक्षत्रे मकररासो जातवत्याः यजमानसः कुटुम्बानायुष्याभिवृद्ध्यर्थं यजमानस्य पालिङ्गुलगोत्रोद्भवस्य श्रीनिवास चैतन्य नामधेयस्य मखा नक्षत्रे सिंहरासो जातस्य यजमानस्य रूपा नामधेयवत्याः स्वाति नक्षत्रे तुलारासो जातवत्याः यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य भंसल गोत्रोद्भवस्य अवधेश भंसल नामधेयस्य अश्विनी नक्षत्रे मेषरासो जातस्य ऋतिका इनुमूर्ति नामधेयवत्याः उत्तरफल्गुनी नक्षत्र जातवत्याः भंसल गोत्रोद्भवस्य अजितेश भंसल नामधेयस्य अश्विनी नक्षत्रे मेषरासो जातवत्याः यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानसः भंसल गोत्रोद्भवस्य सुखपाल भंसल नामधेयस्य उषा भंसल नामधेयस्य यजमानसः कुटुम्बानायुष्याभिवृद्ध्यर्थं यजमानस्य अक्षत्रे गोत्रोद्भवस्य सुरेश नामधेयस्य रेवती नक्षत्रे मीनरासो जातस्य यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य सुशालगोत्रोद्भवस्य अनन्तल वेङ्कटलिखिता नामधेयवत्याः भरणी नक्षत्रे मेषरासो जातवत्याः यजमानस्य सुशीलगोत्रोद्भवस्य मणिकण्ठा नामधेयस्य भरणी नक्षत्रे मेषरासो जातस्य यजमानसः कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य
वसुकुलेटगोत्रोद्भवस्य अभिलाषनामधेयस्य रेवती नक्षत्रेमेन्द्रासो जातस्य शीतलकिरणनामधेयत्याः अश्विनी नक्षत्रेमेन्द्रासो यजमानसह कुटुम्बानायुष्या वृद्ध्यर्थं श्री आराध्यानामधेयत्याः यजमानसह कुटुम्बानायुष्या वृद्ध्यर्थं यजमानसह पच्चपालगोत्रोद्भवस्य सुधीर्नामधेयस्य शशिकलानामधेयत्याः सायुतेनामधेयस्य यजमानसह कुटुम्बानामायुष्या वृद्ध्यर्थं यजमान चरकुनोलगोत्रोद्भवस्य अशोककुमारनामधेयस्य राधिकानामधेयत्याः वंशीकृष्णानामधेयस्य यजमानसह कुटुम्बानामायुष्या वृद्ध्यर्थं यजमानस्य काश्यपगोत्रोद्भवस्य लावण्यासुप्रियानामधेयत्याः यजमानसह कुटुम्बानामायुष्या वृद्ध्यर्थं यजमानसह देवभद्रब्रह्मस्य गोत्रोद्भवस्य रमेश कुमारनामधेयस्य आश्लेषा नक्षत्रे कर्काटकरासो जातस्य यजमानस्य कुमार्या सूर्य साई पूजितानामधेयत्याः हस्ता नक्षत्रे कन्यायाः जातस्य यजमानसह कुटुम्बानाम् आयुष्या वृद्ध्यर्थं यजमानस्य परिस्यङ्ग ब्रह्मस्य गोत्रोद्भवस्य जगन्नाथरावनामधेयस्य अश्विनी नक्षत्रे मेषरासो जातस्य वेङ्कटलक्ष्मीनामधेयत्याः पूर्वाषाढ नक्षत्रे धनुरासो जातवत्याः यजमानस्य मोहिनी अन्नपूर्णा पद्मावती नामधेयत्याः पूर्वफल्गुनी नक्षत्रे सिंहरासो जातवत्याः यजमानसह कुटुम्बानाम् आयुष्या वृद्ध्यर्थं यजमानस्य गार्गस गोत्रोद्भवस्य भरतजीनी नामधेयस्य गंगा भवानी जीनी नामधेयत्याः हेमाजीनी नामधेयत्याः जयजीनी नामधेयस्य यजमानसह कुटुम्बानाम् आयुष्या वृद्ध्यर्थं यजमानस्य कर्मलगोत्रोद्भवस्य वेङ्कटरमणानामधेयस्य वीणा नामधेयत्याः प्रदीप नामधेयस्य सुष्मिता नामधेयत्याः राकेश नामधेयस्य यजमानसह कुटुम्बानाम् आयुष्या वृद्ध्यर्थं यजमानस्य नल्लवेणुगोत्रोद्भवस्य सुभाषचन्द्र नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकरासो जातवत्याः यजमानस्य स्पन्दना नामधेयत्याः उत्तराभाद्रा नक्षत्रे मीनरासो जातवत्याः यजमानसह कुटुम्बानाम् आयुष्या वृद्ध्यर्थं यजमानस्य नागलगोत्रोद्भवस्य ममता नामधेयत्याः यजमानसह कुटुम्बानाम् आयुष्या वृद्ध्यर्थं यजमानस्य काश्यपगोत्रोद्भवस्य सतीश नामधेयस्य स्वाति नक्षत्रे तुलारासो जातस्य हरिणी नामधेयत्याः चित्ता नक्षत्रे कन्यारासो जातवत्याः नैत्रन्नामधेयस्य अनुराधा नक्षत्रे वृश्चिकरासो जातस्य यजमानसह कुटुम्बानाम् आयुष्या वृद्ध्यर्थं यजमानस्य भारद्वाजगोत्रोद्भवस्य शिवकुमार नामधेयस्य अनुराधा नक्षत्रे वृश्चिकरासो जातस्य स्वाति जानकी नामधेयत्याः स्वाति नक्षत्रे तुलारासो जातवत्याः सुप्रीता नामधेयत्याः स्वाति नक्षत्रे तुलारासो जातवत्याः यजमानसह कुटुम्बानाम् आयुष्या वृद्ध्यर्थं यजमानस्य रेचल्लगोत्रोद्भवस्य रवितेजा नामधेयस्य यजमानसह कुटुम्बानाम् आयुष्या वृद्ध्यर्थं पूर्वसंकल्प प्रकारेण संकल्पिता 27 आह्निक दीक्षा पूर्वक समस्त यजमानस्य समस्त सन्मंगलानि वाप्त्यर्थं सकल श्रेयोभिवृद्ध्यर्थं सर्वत्र दिग्विजयता सिद्ध्यर्थं समस्त पितृदोष सर्पदोष निवारण सिद्धि द्वारा संकल्पित कार्य सर्वत्र दिग्विजयता सिद्ध्यर्थे सकल नरबाधा दृष्टिदोष शत्रुबाधा निवारण सिद्ध्यर्थे संकल्पित सप्तविंशताह्निक दीक्षा पूर्वक राहु ग्रह केतुगण जपाख्यं कर्म करिष्ये अद्य द्वितीय दिवसे राहु ग्रह केतुगण जपाख्यं यथाशक्तिं कर्म करिष्ये। ओम तदंग गणपति प्रार्थनं करिष्ये। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सेदसादनं गणपति प्रसाद सिद्धिरस्तु। प्रणो देवी सरस्वती वाजयभिर्वाजनीवती दीनामवित्रीवतु। श्री महासरस्वती प्रसाद सिद्धिरस्तु। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। श्री गुरुकटाक्ष सिद्धिरस्तु। ओम आसच्चेन सावर्तमानो निवेशेन प्रमत्यं च हिरण्येन सौतारहेन देवो यारभूनावपश्यन्नो अग्निं दूतं प्रणीमहे होतारं विश्ववेदसं अस्य यज्ञस्य कृतं तद्रुद्राय प्रचेदसे मेष्टमाय गव्यसे वोचे मसन्तमघं हृदे अधिदेवता प्रत्यदेवता सहिता सूर्यग्रह प्रसाद सिद्धिरस्तु। आप्याय स्वसमेतुते विश्वतः सोम वृष्णेयं भवावाजस्य संघते अप्सु मे सोमो ब्रवीदन्तर विश्वानि भेषज अग्निं च विश्वसंभो वापश्च विश्ववेशजीः गौरी बिम्बाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बहुषी सहस्राक्षरा प्रमेय व्योमन् अधिदेवता प्रत्यदेवता सहिता चंद्रग्रह प्रसाद सिद्धिरस्तु। अग्निर्मूर्धा अयम् अपागं त्रेतागुं सुचिन्वति स्योना पृथ्वी भवान् अक्षरा निवेशनि इच्छानसमसप्रदाः क्षेत्रस्य पतनावेगं इतेनैव जयामसि
गानस्वंवोषित्नवास्म मुटाकीदृशे अधिदेवता प्रच्छद्देवता सहिता अंगारकग्रह प्रसादरस्तु ओम उद्वज्यस्वाग्ने प्रतिचाकुकीय निष्ठा पूर्ते सकं सुजेतामीञ्च पुनः युवान्वादा गुंसीत्वैदन्तमीतम् इदं विष्णुर्विचक्रमेत्रेधा निदेदं समो नमस्य पागुंसुरे सहस्रशीर्षा वृषहस्राक्षः सहस्रपाद स भौमिं विश्रुतौर्त्वा तिष्ठत्साग्रं तदेवता प्रच्छद्देवता सहिता बुधग्रह प्रसाद सिद्धिरस्तु ओम बृहस्पते देयोर्हाद्युमद्विभागतमज्जनेषु यद्दीरेच्छवसत्त प्रजा तदस्मासु ध्रुवनं देहि चित्रं ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विसेनसुरुचोवेन आवह समुद्नीयात्मास्य विष्णा सतश्चयो नमस्तश्च विवः इन्द्रं वो विश्वस्वामहे जनेभ्यः अस्माकमस्तु केवलः अधिदेवता पृच्छद्देवता सहित बृहस्पतिग्रह प्रसाद सिद्धिरस्तु ओम शुक्रन्ते न्यज्जदन्ते न्यज्जरूपे हनीद्योदिवासी विश्वाहिमाया स्वधामो बध्नाते पुष्यनिहरातिरस्तु इंद्राणी मासनार सुपत्नी महानस्रवं मह्यस्या परञ्जनरसामर्ते पतिः इन्द्रमरुत्वा हि पाहि सोमविदासार्यातपस्तस्य तव प्रणीति तव सूरशर्मन्नावासन्ति कवयस्यज्ञाः अधिदेवता प्रत्यदेवता सहिता शुक्रग्रह प्रसाद सिद्धिरस्तु समग्निरग्निस्करश्चन्नस्तवद सूर्यः संघातो वात्वरपापस्वदः यमाय सोमगुंसुन्त यमायजूदाभिः यमगुंहेज्ञो गच्छद्विघ्नदूतोरं कृतः प्रजापतेन त्वदेतान्यो विश्वाजातानि प्रता बभूव यत्कामास्ते जुहमस्तन्नोऽस्तु वैद्युस्यामपतयोरिजिना अधिदेवता प्रत्यदेवता सहिता शनेश्चरग्रह प्रसाद सिद्धिरस्तु ओम कयानिश्चित्रा भवदूती सदा तदस्सखा कया सचिष्टया वृता आयङ्गो प्रक्रमितसन्मातरं पुनः पितरं सुमः नमोस्तु सर्पेभ्यो एके च पृथिवी मनु ये अन्तरिक्षे दिवितेभ्यः सर्पेभ्यो नमः अधिदेवता प्रत्यदेवता सहिता राहुग्रह प्रसाद सिद्धिरस्तु केतुं ब्रह्मन्नकेतवेपेसो मर्यापेससे समशब्दजायनाः सचित्रचित्रन्तमस्मे चित्रक्षत्रचित्रतमं वयोधां चन्द्रं रयिं पुरवीरं बृहन्द्राभिहृते वस्व ब्रह्मदेवानां पदवीकवीनां ऋषिकुप्तानामैषो मृगानां सेनो गृध्रानागं सुप्रवणानागं सोमपुत्रमत्केतरे बन्नो ओम केतुगणप्रसाद देवता प्रत्यदेवता सहित केतुगणप्रसाद सिद्धिरस्तु ओम त्रयम्बकमिजामहे सुगन्धिं पुष्टिवर्धनं गुरुवारकमिबन्धनां क्षोक्षेमामृतात् अपमुक्षमपक्षतमवेद सर्वं जहि अटाग्नाग्नावहायस्कोशं सहस्रनं परं मृत्योनुप्रहेवन्दानिस्ते सुत्रो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीयुमान प्रजाकुङ्गैरिशोमोत वीरान् मृत्युत्रय प्रसाद सिद्धिरस्तु आयुर्दाग्नेः षोडशानां वृतप्रदीको भृतयो निरेधि भृतं वीत्वा मृगचारगव्यं पितयो भद्रमपृक्षतारिमम् ओम आयुर्देवता प्रसाद सिद्धिरस्तु ओम इन्द्रं वो विश्वस्वामहे जनेभ्यः अस्माकमस्तु केवलः इंद्रादि दिक्पालक देवता प्रसाद सिद्धिरस्तु ओम श्री वाणी हिरण्यगर्भाभ्यां नमः आनी हिरण्यगर्भ प्रसाद सिद्धिरस्तु श्री लक्ष्मी नारायणाभ्यां नमः श्री लक्ष्मी नारायण प्रसाद सिद्धिरस्तु ओम गौरी उमा महेश्वराभ्यां नमः श्री गौरी रुद्र प्रसाद सिद्धिरस्तु धास्तु ओम संकल्पित यजमानस्य समस्त कार्य दिव्यता सिद्ध्यर्थे संकल्पित कार्य सिद्ध्यर्थे संकल्पित राहुग्रह केतुगण जपांगत्वेन राहुग्रह प्रीत्यर्थे राहुग्रह जपाख्यं कर्म करिष्ये ओम अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भ संभूतं सम्राहुं प्रणमाम्यहम् ओम लं पृथ्वीतत्त्वात्मने राहुग्रह देवताभ्यो नमो नमः गन्धं प्रकल्पयामि हम आकाशतत्त्वात्मने राहुग्रह देवताभ्यो नमो नमः पुष्पं प्रकल्पयामि यं वायुतत्त्वात्मने राहुग्रह देवताभ्यो नमो नमः धूपं प्रकल्पयामि रं तेजस्तत्त्वात्मने राहुग्रह देवताभ्यो नमो नमः दीपं प्रकल्पयामि वम अमृतत्वात्मने राहुग्रह देवताभ्यो नमो नमः अमृतनिवेदनं प्रकल्पयामि संसर्वतत्त्वात्मने राहुग्रह देवताभ्यो नमो नमः ताम्बूला सर्वोपचार पूजां प्रकल्पयामि ओम कयानिश्चित्रा भवतूति सदा वदस्सका कया सचिष्टया व्रता आयंगो प्रसुरकर्मदर्शनं मात्रं पुनः पितरं च प्रेंसुवः नमोस्तु सर्पेभ्यो एके च पृथिवी मनु एन्तरिक्षे देवतेभ्यः सर्पेभ्यो नमः ओम मामाले महामाये सर्वशक्ति स्वरूपिणे शुद्धेन सुस्वाहां अविघ्नं कुर्मालयत्वं जपकार्य सिद्ध्यर्थं सिद्धये कयानश्रा भूतविसदा वत्सका कयाश्रयावतकयानश्रा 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 भूतविसदा वत्सका